श्री नृसिंह अष्टोत्तर शतनामावलि श्रीमद कलंक परिपूर्ण शशिकोटि श्रीधर मनोगर सदा पटल कांत पालय कृपालय भवाम्बुधि निमग्नम दैत्यवर काल नरसिंह नरसिंह पाद कमलावनत पादकि जनानां पाद कदमानल पद त्रिवर केतो भावन परायण भवात्रिधरयाम पाहि कृपयैव नरसिंह नरसिंह तुङ्गनख पङ्क्ति दलितासुरवराश्रित पङ्कनव कुङ्कुम विपङ्कित महोरः पण्डित निधान कमलालय नमस्ते पङ्कज निषण नरसिंह नरसिंह त्वयि रक्षति रक्षकैः किमन्यैः त्वयि च रक्षति रक्षकैः किमन्यैः इति निश्चितधीश्रयामि नित्यम् नृगरे वेगवती तटाश्रयम् त्वाम् ओम् श्री नारसिंहाय नमः ओम् महासिंहाय नमः ओम् दिव्यसिंहाय नमः ओम् महाबलाय नमः ओम् उग्रसिंहाय नमः ओम् महादेवाय नमः ओम् उपेन्द्राय नमः ओम् अग्निलोचनाय नमः ओम् रौद्राय नमः ओम् शौरये नमः ओम् महावीराय नमः ओम् सुविक्रमपराक्रमाय नमः ओम् हरिकोलाहलाय नमः ओम् चक्रिणे नमः ओम् विजयाय नमः ओम् जयाय नमः ओम् अव्ययाय नमः ओम् दैत्यान्तकाय नमः ओम् परब्रह्मणे नमः ओम् अघोराय नमः ओम् घोरविक्रमाय नमः ओम् ज्वालामुखाय नमः ओम् ज्वालामालिने नमः ओम् महाज्वालाय नमः ओम् महाप्रभवे नमः ओम् निटिलाक्षाय नमः ओम् सहस्राक्षाय नमः ओम् दुर्निरीक्षाय नमः ओम् प्रतापनाय नमः ओम् महादंष्ट्रायुधाय नमः ओम् प्राज्ञाय नमः ओम् हिरण्यकनिरूदनाय नमः ओम् चण्डकोपिने नमः ओम् सुरारिघ्नाय नमः ओम् सदातिघ्नाय नमः ओम् सदाशिवाय नमः ओम् गुणभद्राय नमः ओम् महाभद्राय नमः ओम् बलभद्राय नमः ओम् सुभद्रकाय नमः ओम् कराळाय नमः ओम् विकराळाय नमः ओम् विकर्त्रे नमः ओम् सर्वकर्तृकाय नमः ओम् भैरवाडम्बराय नमः ओम् दिव्याय नमः ओम् अगम्याय नमः ओम् सर्वशत्रुजिते नमः ओम् अमोघास्त्राय नमः ओम् शस्त्रधराय नमः ओम् हव्यकूटाय नमः ओम् सुरेश्वराय नमः ओम् दगत्रभागवे नमः ओम् वज्रणकाय नमः ओम् सर्वसिद्धजे नमः ओम् जनार्दनाय नमः ओम् अनन्ताय नमः ओम् भगवते नमः ओम् स्थूलाय नमः ओम् अगम्याय नमः ओम् परावराय नमः ओम् सर्वमन्त्रैकरूपाय नमः ओम् सर्वयन्त्रविधारणाय नमः ओम् अव्ययाय नमः ओम् परमानन्दाय नमः ओम् कालजिते नमः ओम् खगवाघनाय नमः ओम् भक्तादिवत्सलाय नमः ओम् अव्यक्ताय नमः ओम् सुव्यक्ताय नमः ओम् सुलभाय नमः ओम् शुचये नमः ओम् लोकैकनायकाय नमः ओम् सर्वाय नमः ओम् शरणागतवत्सलाय नमः ओम् धीराय नमः ओम् धराय नमः ओम् सर्वज्ञाय नमः ओम् भीमाय नमः ओम् भीमपराक्रमाय नमः ओम् देवप्रियाय नमः ओम् नुतः पूज्याय नमः ओम् भवकृते नमः ओम् परमेश्वराय नमः ओम् श्रीवत्सवक्रते नमः ओम् श्रीवासाय नमः ओम् विभवे नमः ओम् सङ्कर्षणाय नमः ओम् प्रभवे नमः ओम् त्रिविक्रमाय नमः ओम् त्रिलोकात्मने नमः ओम् कालाय नमः ओम् सर्वेश्वरेश्वराय नमः ओम् विश्वम्भराय नमः ओम् स्थिराभार्याय नमः ओम् अच्युताय नमः ओम् पुरुषोत्तमाय नमः ओम् अधोक्षजाय नमः ओम् अक्षजाय नमः ओम् सेव्याय नमः ओम् वनमालिने नमः ओम् प्रकम्पनाय नमः ओम् गुरवे नमः ओम् लोकगुरवे नमः ओम् सृष्ट्रे नमः ओम् परस्मै ज्योतिषे नमः ओम् पराजनाय नमः ओम् श्रीलक्ष्मीनारसिंह
परब्रह्मणे नमः। मङ्गलं स्तम्भडिम्बाय मङ्गलं मृत्युमृत्यवे मङ्गलं रुद्ररूपाय नारसिंहाय मङ्गलम्।